नमस्कार दोस्तों, आजे आपणे धोरण 9 संस्कृत विषयना पाठ नंबर 17 आचार्य चरकः ना स्वाध्यायनु संपूर्ण सॉल्यूशन जोईशुं। तो शुरू करिए प्रश्न नंबर 1 थी। विकल्पेभ्यः समुचितं उत्तरं चिनुत। पेलू, चरक संहितायाः प्रकरणेषु कति अध्यायाः सन्ति? तो जवाब आवशे विकल्प क 120। बीजू, हिताहार विहार सेवी नरह किद्रशो भवति? तो जवाब आवशे विकल्प क अरोगी। त्यार पछी जोईए त्रीजो, ज्वरह शब्दस्य अर्थः क? तो जवाब आवशे विकल्प ख ताव। चौथो, उचितः शब्दस्य विरुद्धार्थः क? तो जवाब आवशे विकल्प घ अनुचितः। त्यार पछी जोईए पांचमो, रोग रहित शब्दस्य समास प्रकारं लिखित? तो जवाब आवशे विकल्प ग तृतीया तत्पुरुष। छठो, कुत्रापि शब्दस्य योग्य संधि विच्छेदम दर्श्यत? तो जवाब आवशे विकल्प ख कुत्र वत्ता अपि। त्यार पछी प्रश्न नंबर 2, अध्योलिखितानां प्रश्नानां उत्तराणि संस्कृत भाषायां लिखत। पेलू, आचार्य चरकस्य कः ग्रन्थः सुप्रसिद्ध वर्तत? उत्तर, चरक संहितानां आचार्य चरकस्य ग्रन्थः सुप्रसिद्धः वर्तते। बीजू, चरकस्य ग्रन्थे कस्य व्याख्यानं वति? उत्तर, चरकस्य ग्रन्थे सहसदवयं औषधयोगाना विस्तृत व्याख्यान वर्तते। त्यार पछी अगळ जोईए त्रीजो सवाल, औषधस्य आवश्यकता कदा भवति? उत्तर, यदा रोगः शरीरे प्रविशति तदा औषधस्य आवश्यकता भवति। चौथो, स्वास्थ्ये कस्य प्रभावो भवति? उत्तर, स्वास्थ्ये व्यवहारस्य प्रभावो भवति। प्रश्न नंबर 3, रेखांकित पदानि आधृत्य प्रश्नवाक्यम रचयत। अहीं आपने आपेलू छे, चरक आचार्यस्य चरक संहिता नामकः सुप्रसिद्धः ग्रन्थः वर्तते। तो उत्तर, कस्य चरक संहिता नामकः सुप्रसिद्धः ग्रन्थः वर्तते। बीजो सवाल, चरक आचार्यः भारते औषध विज्ञानस्य प्रवर्तकः इति मन्यते। उत्तर, कः भारते औषध विज्ञानस्य प्रवर्तकः इति मन्यते। त्यार पछी जोईए त्रीजो, मानवेन सम्यक व्यवहारः करणीयः? उत्तर, केन सम्यक व्यवहारः करणीयः। त्यार पछी आपणे जोईए प्रश्न नंबर 4, वर्ग सहितुं अनुनासिक पदं लिखत। उदाहरण, संजात, तो च वर्ग सज्जातः। એ રીતે પહેલું આપેલું છે પરંતુ, તો ત વર્ગ પરંતુ। બીજું છે તદાનીતમ, એટલે ત વર્ગ તદાનીતમ। ત્યાર પછી ત્રીજું છે સમમિલ્ય, તો પ વર્ગ સમમિલ્ય। ચોથું છે અંગમ, ક વર્ગ એટલે કે અંગમ। ત્યાર પછી પ્રશ્ન નંબર 5, અદ્યોતતાનામ વાક્યાનામ ગુર્જર ભાષાયામ અનુવાદ કુરુત। પહેલું, આયુર્વેદસ્ય પ્રાચીનતમેષુ વિશ્વવિખ્યાતેષુ ચ ગ્રંથેષુ અસ્યમ ગણના ભવતિ। तो अहीं आपणे अनुवाद आ प्रमाणे करी शकीए, आयुर्वेदना सौथी जूना अने विश्व प्रसिद्ध ग्रंथोमां आनी गणतरी थाय छे। त्यार पछी बीजू, अत्र प्रायः सहस्त्रद्वयं औषधयोगानां विस्तृतं व्याख्यानमस्ति। अनुवाद, अहीं लगभग 2000 औषधयोगोनुं विस्तृत वर्णन छे। त्रीजू, निखिलमपि आयुर्वेद साहित्यं आचार्य चरकस्य उच्छिष्टतमस्ति। अनुवाद, आखुई आयुर्वेद साहित्य आचार्य चरकनु एठो छे। चौथो, यह नरह हितस्य आहारस्य विहारस्यश्च सेवनम करोति सह रोगरहितो भवति। अनुवाद, जे मानस हितकारी आहार अने विहारनु सेवन करे छे ते रोगरहित थाय छे। पांचमो, यदा रोगः शरीरे प्रविष्टो भवति तदा औषधस्य आवश्यकता भवति। अनुवाद, જ્યારે રોગ શરીરમાં પ્રવેશે છે ત્યારે ઔષધની જરૂર હોય છે। આ પાઠનો ધ્યાનપૂર્વક અભ્યાસ કરવા બદલ આપ સર્વનો ખૂબ ખૂબ આભાર। ફરી મળીશું આપણે એક નવા પાઠના સ્વાધ્યાયના સોલ્યુશન સાથે। આ વિડીયોના ડિસ્ક્રિપ્શન બોક્સની અંદર તમને બધા જ પાઠના સ્વાધ્યાયના સોલ્યુશનની લિંક આપેલી છે। તો આ વિડીયો તમે તમારા દોસ્તો, મિત્રો, ભાઈબંધો વગેરે સાથે જરૂરથી શેર કરજો, જેથી તેઓ પણ આ પાઠનો લાભ લઈ શકે।